नमस्ते प्रिय प्रेक्षकाः। अत्राहं श्रीमद मेल्पत्तूर नारायण भट्टदिरिपादेन विरचितात् श्रीमन्नारायणीयात् अष्टाङ्गयोगः तत्सिद्धिप्रकारश्च इति चतुर्थ दशकात् उद्धृतं चतुर्थं पद्यं पठामि। अस्फुटे वपुषि ते प्रयत्नतो धारयेमधिषणां मुहुर्मुहुः तेन भक्तिरसमन्दरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः। अथ श्लोकस्य अस्य पदच्छेदः। अस्फुटे वपुषि ते प्रयत्नतः धारयेम धिषणां मुहुर्मुहुः तेन भक्तिरसम् अन्तः आर्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः। अथ श्लोकस्य अस्य अन्वयः। वयं ते अस्फुटे वपुषि प्रयत्नतः धिषणां मुहुः धारयेम भवदङ्घ्रिचिन्तकाः वयं तेन भक्तिरसम् अन्तः आर्द्रतां च उद्वहेम। अथ श्लोकस्य सारांशः। हे भगवन्, भवतः अव्यक्तस्वरूपं मनसि पुनः पुनः स्थापयन् पादारविन्दान् स्मारं तथा लभ्यमानं भक्तिरसं हृदयार्द्रतां च अनुभोक्तुं भविता। धन्यवादः।